अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परा अवन्तिकाया विहिताकारं मुक्तिप्रदानाय च सज्जनानां कालमुक्त्यो परिरक्षणार्थं वन्दे महाकाल महासुरेशम्। वैदिक विश्वविद्यालय द्वारा भारतीय ज्ञान परंपरा शिक्षा मंत्रालयस्य अधीने या संस्था अस्ति तया तस्याः अपि तत्त्वावधाने इदं वैदिक विज्ञान सम्मेलनं प्रवर्तते। चतुर्दिनात्मकं सम्मेलनमिदं प्रप्रथमं मम विश्वविद्यालय पक्षतः सम्मेलनाय शुभकामनाः अभिनन्दनानि च। अस्मिन् सत्रे तथा पूर्वसत्रे मम ईषत् मात्रं भागं स्वीकर्तुम् अवसरः प्राप्तः। अत्र विद्यमानाः एतस्य विश्वविद्यालयस्य परमादरणीयाः कुलपतयः अस्मदाचार्यतत्त्वाः राणीसदाशिवमूर्तिमहोदयाः एवम् अत्र उपस्थिताः एतस्य सत्रस्य विषयोपस्थापकाः आदरणीयाः आचार्याः राममोहनवर्याः एवम् एतस्य कार्यक्रमस्य सञ्चालकाः अत्र उपविष्टाः मम प्रिय सर्वे बान्धवाः मित्राणि संस्कृतप्रियजनाः सर्वे प्रातः प्रतिदिश्च सर्वेभ्यः नमस्कारः। अत्र राममोहनवर्येण शुल्बसूत्रस्य किञ्चित् पार्श्वभूमिं स्वीकृत्य भारतीय ज्योतिर्विज्ञानविषये अस्माकम् उपलब्धयः तेषां विषये अत्र एकं सम्यक् प्रतिपादनम् अभवत्। वस्तुतः भारतीय ज्ञानपरम्परायाः ज्ञानेन तत्र वस्तुतः किम् आसीत् इति ज्ञानेन अस्माकम् अभिमानस्य वर्धनं भवति। तेन प्राप्तज्ञानेन तस्य अवगमनेन इतोपि वयम् अग्रे गन्तुम् उत्साहं प्राप्नुमः इति एतादृशस्य सम्मेलनस्य मुख्य उद्देशः। कारणं बहवः पृच्छन्ति एतादृश सम्मेलनेषु यत्किमपि पूर्वमासीत् तस्य वयं विवरणं कुर्मः अग्रे किम् इति। वस्तुतः एतादृशानि सम्मेलनानि पूर्वकार्याणां मन्थनं कृत्वा ततः पुनः तत्र विद्यमानानाम् इतोपि अधिकज्ञानानामपि सम्पादनं तत्र पुनः संशोधनम् इत्यादि मूलभूतकार्याणि वस्तुतः अत्र भवति। तदर्थमेव एतादृशानि सम्मेलनानि भवन्ति। तर्हि अत्र किञ्चित् वैदिकविज्ञानम् इति डैमेन्शन् स्वीकृत्य एतत् सम्मेलनमिदं प्रवर्तते। तत्र अहम् एकं वाक्यं स्मरामि। स्वामिनः विवेकानन्दस्य वाक्यमिदमस्ति, आत्म उद्दीपकाः यावन्तः प्रत्ययाः लोके उदिताः सन्ति ते सर्वे सर्वासामपि विद्याशाखानामपि वस्तुतः मूलमिति भारते अस्ति इति। अर्थात् विश्वे यावत्यः विद्याशाखाः सन्ति अथवा चिन्तोद्दीपकाः विचाराः आगताः सन्ति तेषां सर्वेषां मूलं भारते अस्ति इति वयं प्रमाणबुद्ध्या चिन्तयामः चेत् अवगन्तुं शक्नुमः इति वयं विवेकानन्दसाहित्यसर्वस्वे पठितुं शक्नुमः। अपरः एकः विल्काक्स् इति एकः पाश्चात्यविदुषी अस्ति। मिस् विल्काक्स् इति सा वस्तुतः भारतस्य वेदमूलकविषयाणाम् अध्ययनं कृतवती अस्ति। अनन्तरं सा
पूर्णरूपेण वेदेषु वैदिककाले वेद उपनिषत्पर्यन्तम् अनन्तरं तदग्रिमकालेपि तत्र भारतस्य एकेषु साहित्येषु वस्तुतः राजनीतिविचारः, धर्मः, आध्यात्मिकता, आर्थिकविचारः, राजनैतिकविचारः, सामूहिकस्थितिः इत्यादि विषयेषु सा अध्ययनं कृत्वा तस्याः अतीव प्रसिद्धं ग्रन्थः वर्तते प्रसिद्धः। तत्र सा वदति तत्र भारतस्य विचारधारा इत्युक्ते तत् केवलम् आध्यात्मिकधारा इति नास्ति, केवलं धार्मिकधारा इति नास्ति। तत्र वस्तुतः ते इदानीं पर्यन्तं विज्ञानक्षेत्रे याः उपलब्धयः सन्ति तासु सर्वासु विषयेषु भारतस्य दृष्टिः आसीत् इति उदाहरणसहितं सा तत्र प्रतिपादयति। इलेक्ट्रिसिटी, विद्युत्, रेडियम्, इलेक्ट्रान्, एरोप्लेन् इत्यादि सर्वविषयेषु वस्तुतः अस्माकं मूलभूतविचारः कः, अस्माकं चिन्तनं कथमासीत्, तस्मिन् विषये अस्माकं स्पर्शः आसीत् इति विलियम् विल्कोक्स् इति सापि प्रतिपादयति। वयं वेदेषु वयं पश्यामः, इदानीम् एक आस्पेक्ट् मध्ये महोदयः उक्तवान्, तादृश अनेकेषु विषयेषु वयं सूचनाः द्रष्टुं शक्नुमः। यदा आयुर्वेदविषये वा, यदा सहस्रशः औषधीनां विवरणं वयं तत्र द्रष्टुं शक्नुमः, आयुर्वेदविषये वयं द्रष्टुं शक्नुमः। तत्र यदा शतप्रकारस्य यष्माः, यदा राजयष्मा इति वदति, तस्य तादृशस्य शत वेरैटीस् भिन्नभिन्न तस्य प्रतिपादनं वयं द्रष्टुं शक्नुमः भिन्नभिन्नस्थानेषु। यदा रोगाणां वयं कदाचित् एकैकरोगाः इदानीम् आधुनिकरोगाः भवन्ति, तदा वयम् इतः पूर्वं वयं श्रुतवन्तः इति वयं वदनं कुर्मः। कदाचित् अस्माकं पूर्वजैः एतत् सर्वं प्रणीकृतं स्यात्, वयं न जानीमः तत्र गत्वा। इदानीमपि कोविड् इत्यादिकम् आगतं, तदा वयं विचलिताः जाताः। तदृशं भिन्नभिन्न तत्र यथेष्टं तादृशविषयाणां प्रतिपादनं यदा भ्रूणोपनिषदः आरभ्य सुबलोपनिषत् पर्यन्तम् अस्माकं प्रतिपादनम् अस्ति। अर्थात् यदा सुबलोपनिषत् इत्यत्र पूर्णप्रपञ्चविज्ञानस्य अर्थात् भ्रूणादारभ्य प्रपञ्चविज्ञानपर्यन्तम् उपनिषदि चर्चाः भवन्ति इति तदस्य आशयः। तर्हि एवं वयं पश्यामः चेत् एकत्र गच्छति। अपरन्तु यदा सकालक्रम नावः, अनन्तरं वयं पश्यामः नावः समुद्रीयः इत्यादि प्रयोगाः दृश्यन्ते। यदा शत अलित्रैः युक्ता नौका इत्युक्ते महानौका, यदा तर्हि समुद्रयानविषये प्रतिपादयति नावः समुद्रीयः। अनन्तरं यदा प्रकल्पानां यदा जलविद्युत् जलशक्ति तस्य प्रयोगः, अनन्तरम् अश्मन्मयी पुरी एवं आयसी पुरी इत्यादि इत्यादि अनुपथम्, अन्तःपथम्, विपथम्, आपथम्, प्रपथम् इत्यादि मार्गविशेषाः इत्युक्ते टौन् प्लानिंग इति यदा नगरनिर्माणम् इति इदानीं वयं मेट्रो सिटीस् इत्यादिकं कथयामः, तर्हि मेट्रो सिटीस् इति बहु नवीनः विचारः इति न। कारणम् अश्मत्पुरी यत्र वातावरणानुकूलं कुत्र घण्टेन निर्मितभवनानि अपेक्षितानि भवन्ति, कुत्र लोहे निर्मितभवनानि अपेक्षितानि भवन्ति, आयसी पुरी इत्यादि तत्र वयं द्रष्टुं शक्नुमः मार्गविशेषाः। एतत् सर्वं भारतस्य आर्किटेक्चर् इति यद् दृश्यते तत् केवलं सूचनामात्रं दिक्मात्रसूचनाः इति। तदनन्तरं पुनः यदा तत्र एतादृशप्रार्थनाः अपि दृश्यन्ते, यदा पुल्याः सन्ति तत्र जलं पूरयितुं तत्र कथं जलं पूरणीयं, तदनन्तरं पुनः कृषकाः क्षेत्रेषु कथं जलं पूरयन्ति, तस्मिन् सन्दर्भे याः प्रार्थनाः भवन्ति तादृशम्। अनन्तरं पुनः जलसेचनस्य सूचनाः इत्यादि द्रष्टुं शक्नुमः। यजुर्वेदे इदानीं मेट्रो सिटीस् मध्ये सैकल् कृते एकः मार्गः, पद्भ्यां ये गच्छन्ति पेडेस्ट्रियन्स् तेषां कृते एकः मार्गः इत्यादि इदानीं द्रष्टुं शक्नुमः। यजुर्वेदे यदा स्यन्तनानां कृते एकः मार्गः इत्युक्ते रथानां कृते एकः मार्गः, अनन्तरं भारवाहकानां यानानां कृते अपरः मार्गः इत्यादि लेखाः वयं द्रष्टुं शक्नुमः।
शक्नुमः। तर्हि इदानीं मेट्रो सिटीस् मध्ये वयं पश्यामः बालकानां कृते सैकल् चालयितुम् एकः मार्गः, वयं वृद्धाः आगच्छामः अस्माकं कृते वाकिङ्ग् कृते अपरं ट्राक् इति अपि नवीनसङ्कल्पना तु नास्ति एव। आचार्याः ऋषयः पुरातनाः अस्मदीयाः एव सर्वं मेट्रो सिटी कल्पनां कृत्वा साक्षात्कृतवन्तः। तत् कदाचित् कालान्तरे एतत् सर्वं कुत्रचित् किञ्चित् कालगौरीकृतं तमस्कृतम् इति मम भासते। तदनन्तरं वयम् अग्रे गच्छामः। यदा पुनः वेदेभ्यः अन्ये इतरेषामपि स्थापत्यवेदादीनां धनुर्वेदस्य आयुर्वेदस्य तत्सर्वं योगशास्त्रादीनाम् इदानीं प्रातःकाले तस्य विवरणं जातं। तदनन्तरं वेदैः सह पुनः वेदान्तानां तत् सैन्स् पूर्णं सैन्स् अस्ति। कुत्रापि भारतात् बहिः तादृशचिन्तनं तु आरभ्यते जातमस्ति। यदा तस्मिन् विषये तु अहम् अत्र विवरणं न करोमि। शिक्षाकल्प व्याकरणं निरुक्तादयः आचार्यः इदानीं शुल्बसूत्रस्य प्रतिपादनं कृतमस्ति। यदा तत्र शब्दसूत्रं, विद्यसूत्रं, धर्मसूत्रं, शुल्बसूत्रं तत्र एकैकस्य विषये वयं जानीमः। यदा अत्र विश्वविद्यालयस्य आचार्याः उपविष्टाः तेषां पुरतः एतस्य विवरणस्य आवश्यकता नास्ति इति अहं पश्यामि। किञ्चित् वयम् अग्रे गच्छामः, किञ्चित् उपनिषदि वयं पश्यामः। तर्हि यदा ये वेदान्तैः सह उपनिषदः अपि अभ्यासः अपेक्षितः इति तस्मिन् काले वदति स्म। यदा पराविद्या अपराविद्या इति ज्ञानं विज्ञानम् उभयमपि सन्तुलितम् आसीत् अस्माकं शास्त्रेषु ज्ञाने, अस्माकं ज्ञानभण्डागारे वयं पश्यामः। यदा सामान्यतः विशेषतः सामान्यं प्रति अथवा मूलज्ञानं प्रति गमनमिति अस्माकम् एकः सङ्कल्पः अस्ति। एतत् अस्माकम् एकः पैराडैम्, अस्माकं विचारधारा। वयं पश्यामः एतत् मूलज्ञानेन इतरेषां सर्वेषां ज्ञानं भवति इति उपनिषदि वयं द्रष्टुं शक्नुमः। भवन्तः यदा केमिस्ट्रि इति विषयं रसतन्त्रं पठन्ति तत्र वयं पश्यामः यदा मूलकानाम् अध्ययनं भवति, बेसिक् एलिमेण्ट्स् इति तत्र भवति। बेसिक् एलिमेण्ट्स् इति यदा तस्य आविष्कारः जातः पुनः रासवस्तूनाम् अध्ययनाय मूलकानाम् अध्ययनं पर्याप्तम् इति आगतम्। तत् वयं पश्यामः। तेन कारणेन वयं विद्यालयेषु यदा पठामः पीरियोडिकल् टेबल् इति वयं पठामः। वस्तुतः पीरियोडिकल् टेबल् इत्यस्य मूलतः आशयः अस्ति मूलज्ञानेन सर्वेषां ज्ञानं भवति इति तत्र अस्ति। एतदेव वयम् उपनिषत् मध्ये द्रष्टुं शक्नुमः। एतत् आधुनिककाले मूलकानां पीरियोडिकल् टेबल् एलिमेण्ट्स् इत्यादिकं वयं पश्यामः। वयं पठामः तत्र उपनिषदि तस्मिन् बहवो विज्ञाने सर्वमिदं विज्ञातं भवति। यत्र मुण्डकोपनिषदि भवति। अनन्तरं ब्रह्मैवेदं विश्वमिदं वरिष्ठं मुण्डकोपनिषत्। एवम् अग्रे वयं पश्यामः चेत् अपरं पश्यतु, एतत् ज्ञास्यति चेत् सर्वं ज्ञातुं शक्यते इति तत्र आत्मनि खलु अरे दृष्टे श्रुते मते विज्ञाने इदं सर्वं विदितं भवति। एवम् इतोपि अग्रे वयं पश्यामः बृहदारण्यकोपनिषदि, अनन्तरं पुनः ऐतरेयोपनिषदि तत्र प्रज्ञानं ब्रह्म एतावत् पर्यन्तं तत्र एतस्य वर्णनं चलति इति वयं द्रष्टुं शक्नुमः। तर्हि पश्यतु, एतदेव वस्तुतः येन ज्ञातेन सर्वमिदं ज्ञातुं शक्यते इति यदा अस्माकं चान्द्रोग्यादि उपनिषत्सु यत् प्रतिपादितमस्ति तस्यैव आविष्कारः अर्थात् मूलज्ञानमेव तस्य इतर विज्ञानक्षेत्रेषु तस्य एप्लिकेशन्। यदा E is equal to mc squared इति वयं वदामः। तद् इलेक्ट्रिसिटि इति एकं वदामः। तद् वयं बल्ब् द्वारा प्रकाशरूपेण भवति, फैन् द्वारा वायुरूपेण भवति। मूलं तत्त्वं भिन्नभिन्नशास्त्रेषु भिन्नभिन्नप्रकारेण तस्य आविष्कारः विज्ञानक्षेत्रे भवति। तर्हि मूलचिन्तनं वयम् उपनिषदि वयं द्रष्टुं शक्नुमः। वयम् अपरं पश्यामः, एतस्यापि एकम् अपरं वदामि। एतदपि वयं पश्यामः, यतोवा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्ति अभिसंविशन्ति तत् ब्रह्म तत् विजिज्ञासस्व इति तत्र उपनिषद् वाक्यं। तदपि एकस्य अनुकूलं वयं द्रष्टुं शक्नुमः। पश्यतु, अत्र
आधुनिकविज्ञाने मॉडर्न साइंस मध्ये तस्य आरम्भकाले तत्र एवमस्ति अनेकम् अनेकः इति एकः विचारः अनेकमिति सत्यम् इति आसीत्। तदनन्तरं पुनः यदा मॉडर्न साइंस किंचित् अग्रे अग्रे चिन्तनम् आरब्धं तदा ते ज्ञातवन्तः अनेकमिति तु नास्ति एकमिति सत्यम् एकमिति सत्यम् इति मॉडर्न साइंस प्रगतकाले अर्थात् तस्य आरम्भकालात् पुनः अग्रे अग्रे इत्युक्ते नानात्वं मिथ्या एकत्वं सत्यम् इति दिशि तच्चिन्तनम् आगतम्। एतदेव अस्माकं पूर्वचिन्तनम् अस्ति। नानात्वम् इति वस्तुतः मिथ्या एकत्वम् इति सत्य ब्रह्म सत्यं जगन् मिथ्या इत्यादि अस्माकम् एकत्वस्य विचारः मूलविचारः। तदेव साइंस् अपि वयं यदा ये साइंस् पठन्ति ते अवगन्तुं शक्नुवन्ति। तत्र एतत् कथम् अग्रे गतमिति तत्र एकः शास्त्रज्ञः अस्ति, तस्य नाम अस्ति एर्विन् श्रोडिंजर् इति। एर्विन् श्रोडिंजर् इति तस्य एकं वाक्यम् अहमत्र उद्धरणं करोमि। कॉन्शियस इज नेवर एक्सपीरियंस्ड इन द प्लूरल ओनली इन द सिंगुलर। Consciousness is a singular of which the plural is unknown. That there is only one thing and that what seems to be a plurality is merely a series of different aspects of this one thing produced by a deception. The Indian Maya. सह ब्रैकेट मध्ये ददाति एतद् अनेकमिति यद् दृश्यते तद् वस्तुतः इंडियन कांसेप्ट ऑफ माया इति सः स्वयं तत्र लिखति ब्रैकेट मध्ये इंडियन माया। एर्विन् श्रोडिंजर् व्हाट इज लाइफ इति तस्य पुस्तकं व्हाट इज लाइफ इति तस्य पुस्तके एतद् वाक्यमस्ति। स्वामी रंगनाथानंद स्वामी वर्याः स्वस्य मेसेजेस् फ्रॉम उपनिषत्स् इति एकं तद् विशिष्टं पुस्तकं। वस्तुतः द एटर्नल वैल्यूज फॉर इंडियन सोसाइटी इति एक सीरीज ऑफ टॉक्स बै स्वामी रंगनाथानंद तद् बहु अत्यन्तम् एतादृश विषये उपकारक एतत् सीरीज अस्ति पंचपुस्तकानां द एटर्नल वैल्यूज फॉर अ चेंजिंग सोसाइटी इति तत्र 4 वॉल्यूम्स एंड मेसेजेस फ्रॉम द उपनिषत्स् इति 5th वॉल्यूम। एतत् वस्तुतः एतादृश विषयाणां महान् उल्लेखः तत्र वयं द्रष्टुं शक्नुमः। तद् अग्रे गत्वा वयं क्वांटम फील्ड थियरी इति वयं यत्र पश्यामः तत्रापि वस्तुतः अनेक क्वांटम्स भवन्ति। तत्र फोटोन अनन्तरं तत्र म्यून अनन्तरं पियोन अनन्तरं कयोन इत्यादि पार्टिकल्स एतादृश विषये सर्वं तत्र विचारः भवति। तस्मिन् सन्दर्भेपि एतस्य शक्तिमण्डलस्य अनेक शक्तिमण्डलानि भवन्ति वा एकं भवति वा तस्य मूलरूपेण इति वस्तुतः तस्मिन् विषयेपि यदा भवन्तः जानन्ति तदेकः ग्रन्थः अस्ति टाओ ऑफ फिजिक्स इति पुस्तकमस्ति। टाओ ऑफ फिजिक्स मध्ये फ्रिड्ज ऑफ कैप्रा वदति we may therefore regard matter as being constituted by the regions of space in which the field is extremely intense. There is no place in this new kind of physics both for the field and matter, for the field is the only reality. Only reality the saha Einstein caught karoti fridge of Capra Tao of physics. तर्हि एवं पश्यामः चेत् विभिन्न विषयाः वस्तुतः अत्र अस्माकं पुरातन विचारः अस्माकं पैराडैम अस्माकं विचारधारा तस्य आधारेण आधुनिक विज्ञानस्य तत्र विकासः इति वयं द्रष्टुं शक्नुमः। एवम् अनेक उदाहरणानि वयं द्रष्टुं शक्नुमः। एडिङ्ग्टन् इति कश्चन अस्ति विज्ञानी। एडिङ्ग्टन् अस्ति तस्य टाइम स्पेस एंड ग्राविटेशन इति एकः ग्रन्थः। एतत् अवश्यं पठनीयः ग्रन्थः। तत्र तस्मिन् ग्रन्थेपि एतादृश विषये वस्तुतः इदं सर्वं यदयम् आत्मा इति तत्र बृहदारण्यक उपनिषत् वाक्यं स्वीकृत्य सः एडिङ्ग्टन् प्रतिपादयति। वस्तुतः इतोपि शक्तिमण्डलानां मूलं शक्तिमण्डलं किमपि स्यात् तद् वस्तुतः भारतीय उपनिषत्सु प्रतिपादितं स्यात् इति सः कन्क्लूड् करोति तत्र। तर्हि विज्ञानस्य कथं तत्र प्रगतिः आसीत् इति वयं द्रष्टुं शक्नुमः। अग्रे गच्छामः तत्रापि एवमस्ति तत्त्वचिन्ता अनन्तरं भौतिकविज्ञानम् एतयोः द्वयोः मध्ये कथं समन्वयः भवति इति बहुत्र वयं तत्रापि द्रष्टुं शक्नुमः। तत्रापि सः सभी एकः महत्त्वपूर्णः विषयः। अनन्तरं
वैदिककालस्य वैज्ञानिकाः ऋषयः, वैदिककालस्य वैज्ञानिकाः ऋषयः, तेषां महान् गणः अस्ति। यदा अथर्वः इति वस्तुतः तस्य उपरि एव अग्निः इति यदा वयं ग्रीक् साहित्येषु प्रोमिथ्यूस् इति एक पात्रमस्ति, प्रोमिथ्यूस् इति वदति, सः अग्निमानीतवान् इति कथयति। तद्वत् भारतस्य वस्तुतः अथर्व ऋषिः अग्नि इति प्रतिभासस्य एतत् भवति इति तत्र तेन कारणेन तेषाम् अंगिरस् इत्यपि नाम अस्ति इति। यदा मन्त्र सहस्राधिक अर्थात् 1612 मन्त्राणां द्रष्टा अस्ति अथर्वः, महान् वैज्ञानिकः आसीत् वस्तुतः अग्निविषये। अनन्तरं पुनः तस्य अनन्तरम् अथर्वस्य अनन्तरं पुनः विश्वामित्रस्यापि अस्ति। विश्वामित्रस्यापि 500 मन्त्राः सन्ति। अनन्तरं तत्र तस्यापि ज्योतिषशास्त्रे तस्य प्रभुत्वं, ज्योतिषशास्त्रे तस्य कांट्रिब्यूशन, ज्योतिषशास्त्रे अत्यन्तः निपुणः शुनशेफस्य आचार्यः एषः विश्वामित्रः इति। पुनः शुनशेफः तद् एते ज्योतिर्विज्ञानी जनाः अधिकं जानन्ति, मम तत्र अधिकम् एतत् नास्ति, परन्तु बहूनां नक्षत्राणाम् इन्वेन्शन् इति वस्तुतः तेषां डिस्कवरी इति शुनशेफस्य कांट्रिब्यूशन। त्रयः अन्ये सन्ति, पराशरः, गृत्समतः, गौतमः। एते वस्तुतः यदा नक्षत्रसमूहानां द्रष्टारः, ते तस्य नाम दत्तवन्तः स्त्या इति। नक्षत्रसमूहानां स्त्या इति उल्लेखः, स्त्या इति तत्र वेदेषु। तस्मादेव पुनः स्टार्, एस्टर् इत्यादि शब्दाः इति वयं कल्पयितुं शक्नुमः, कारणं तत्र समानता दृश्यते। तदनन्तरं पुनः वामदेवः अपि 560 मन्त्राणां द्रष्टा। अनन्तरं बृहस्पतेः द्रष्टा सः, बृहस्पति इति ग्रहस्य स एव तद् डिस्कवरी कृत्वा तस्य प्रतिपादनं कृतवान् इति। एवं वेनभार्गवः, दीर्घतमः, मेधातिथि, गार्ग्यः, लगतः इति वैज्ञानिकानां दीर्घा परम्परा, अस्माकं दीर्घा परम्परा, एकैकस्य कांट्रिब्यूशन इति वस्तुतः अत्यन्तं महत्त्वपूर्ण कांट्रिब्यूशन्स् भवन्ति। तर्हि एवम् एतादृश परम्परा अस्माकम् अस्ति। किमधिकं वदामः, इदानीं प्राणिक् हीलिङ्ग् इति सर्वत्र चलति। प्राणिक् हीलिङ्ग् इति यत् आधुनिकं किमपि इति कथयन्ति। एकं वाक्यं श्रावयामि। एतदस्ति वसिष्ठमहर्षेः एकं मन्त्रात् एकम् अस्ति। हस्ताभ्यां दशशाखाभ्यां जिह्वावाच पुरोगवी अनामयितृभ्यां त्वां ताभ्यां त्व उपस्पृशामसि इति एकः मन्त्रः। प्राणिक् हीलिङ्ग् एतदेव अस्ति। इदानीं प्राणिक् हीलिङ्ग् इत्युक्त्वा ते किं कुर्वन्ति, अस्माकं शरीरस्य समीपं ते हस्तं स्पर्शः न भवति, उपस्पर्शः भवति। उपस्पर्शं कृत्वा किञ्चित् मन्त्रोच्चारणं कृत्वा एवं मन्त्रध्वनिः भवति। अनन्तरम् एवं किञ्चित् स्पर्शः उपस्पर्शं कृत्वा किञ्चित् ईषत् मात्र स्पर्शेण हीलिङ्ग् भवति, रोगनिवारणं भवति इति। एतद् आधुनिकं कुत्र अस्ति? एतदस्ति वेदेषु, एतस्य मन्त्रेषु एतदस्ति। तेन तत्र कथमस्ति, हस्ताभ्यां दशशाखाभ्यां, दशशाखाः इति 10 अङ्गुल्यः, दशशाखाभ्यां। यदा भवन्तः प्राणिक् हीलिङ्ग् अनुभूतवन्तः चेत् अवगन्तुं शक्नुवन्ति। वयमेव निद्रां कुर्मः, ते इदानीं स्पर्शेयुः, इदानीं स्पृशेयुः इति अस्माकं मनसि भावना भवति, परन्तु तन्न भवति। एवमेवं कृत्वा कदाचित् अस्माकं निद्रा भवति, वयं निद्रिताः भवेम, ते उत्थाय गच्छन्ति इति अहम् अनुभूतवान्, अहं जानामि तत्, अहम् अनुभूतवान्। रैकी इति आधुनिककाले तस्य रैकी इति वदति, परन्तु वस्तुतः प्राणिक् हीलिङ्ग् इति तद् वस्तुतः तत्रापि प्रार्थना एवमस्ति। एवं प्रार्थनां करोति, एतेन उपस्पर्शेन यः आमयबाधितः भवति तस्य उपस्पर्शनेन तस्य प्राणशक्तेः न्यूनता भवति, रोगः, तर्हि तस्य प्राणशक्तेः न्यूनतां परिहरतु इति तत्र अस्ति। एवं वयं पश्यामः चेत् आचार्यस्य भरद्वाजस्य, एवं ऋषेः वसिष्ठस्य एतादृश मल्टी डायमेन्शनल् आसीत्। एते सर्वे एकस्मिन् विषये, यदा आधुनिकवैद्यशास्त्रमिव केवलम् अक्षिणां वैद्यः अथवा केवलम् अस्तीनां वैद्यः इति तथा नासीत्।
तदेव अस्माकं हालिस्टिक् व्यू आसीत् अस्माकम् एकेन यदा यदा महोदयः केनापि अत्र उक्तम् एकस्य चिकित्सेन अपरस्य अङ्गस्य रोगः न भवति स्म आयुर्वेदादिषु तत् हालिस्टिक् लुक् आसीत् अस्माकं हालिस्टिक् लुक् कारणेन एतदासीत् तर्हि तादृशः एते ऋषयः एतेषां ऋषीणां काण्ट्रिब्यूशन् एतेषां ऋषीणां विचारः एतेषां ऋषीणाम् आधुनिककाले यदा वयं सस्टैनबल् इति केवलं प्रलापेन किमपि न भवति मूलतः सस्टैनबल् इति अस्माकं विचारधारा आसीत् सो दिस् इस् द टैम् टु द शिफ्टिङ्ग् आफ् पैराडैम् इदानीम् अस्माभिः पैराडैम् शिफ्ट् करणीयं भवति विचारधारा परिवर्तनस्य कालः एषः अर्थात् इदानीं यदा पाश्चात्यविचारधारायाः किञ्चित् रीप्लेस् भवति अस्माकम् एन्शियण्ट् इण्डियन् पैराडैम् द्वारा भारतीय विचारधारा अस्माभिः एतत् करणीयं भवति तदर्थं वस्तुतः उत्साहवर्धनाय शक्तिसञ्चयाय यदा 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 अस्माकं मोबैल् मध्ये किम् एवं भवति खलु तत् चार्जिङ्ग् कुर्मः चार्ज् भवति चेत् बेटरी चार्ज् भवति तत् चार्जिङ्ग् निमित्तं एतादृशविषये चर्चाः बहु अत्यन्तम् अपेक्षिताः ये छात्राः पठन्ति ये संशोधकाः भवन्ति ते तत् एतस्य ज्ञानेन निश्चयेन ते अग्रे गन्तुं शक्नुवन्ति यदा अस्माकं वस्तुतः पूर्णभारतीय एन्शियण्ट् इण्डियन् नालेज् सिस्टम् इति यद् वदति भारतीयज्ञानपरम्परायाः 4 मुख्यभूतबिन्दवः एकं तु अस्माकं कल्चर् एकं तु अस्माकम् ऐडेण्टिटि अपरं तु कल्चर् चतुर्थं तु अस्माकं रिसीव्ड् नालेज् चतुर्थं तु तस्य इकनामिक् वाल्यू एतद् बिन्दुचतुष्टयम् अत्यन्तं महत्त्वपूर्णम् ऐडेण्टिटि इति अस्माकं परिचयः शरीरम् अस्माकं परन्तु परिचयः अपरस्य भवति तथा अस्माकं परिचयः भवति ऐडेण्टिटि एकैकस्य इण्डिविजुवल् अस्माकम् ऐडेण्टिटि भवति भारतीय ऐडेण्टिटि भवति तद्वारा तद् ऐडेण्टिटि इति व्यष्टि भवति तद् किञ्चित् एवं समष्टिरूपेण भवति चेत् कल्चर् तस्य कल्चर् भवति अनन्तरं प्राप्तज्ञानं रिसीव्ड् नालेज् अनन्तरं पुनः ततः अग्रे गमनं तस्य इकनामिक् वाल्यू सर्वदा अयं कालः ज्ञानस्य कालः अयं कालः सेनाशक्तिकालः न अयं कालः ज्ञानसेना न तु युद्धसेना इत्यादिकं न भवति अर्थात् सर्वे इदानीम् अयं कालः नालेज् एक्स्प्लोषन् नालेज् इकानमी नालेज् शेरिङ्ग् इत्यादि नवीनाः शब्दाः इदानीं बहु प्रचलिताः शब्दाः भवन्ति पूर्वं नालेज् शेरिङ्ग् इति नासीत् नालेज् इति गोपनीयमासीत् एकमध्यकालखण्डे तद् वस्तुतः एतं ज्ञानं नाशयितुं यदि ज्ञानं गोपयति तर्हि कः लाभः अस्ति तर्हि नालेज् शेरिङ्ग् इति अनन्तरं नालेज् विज्ञानविस्फोटस्य कालः भवति एषः अनन्तरम् एतद् नालेज् इकानमी भवति कारणं नालेज् इकानमी रूपेण परिवर्तितं भवति तर्हि पेटेण्ट्स् भवति एतद् भवति तद् भवति वयं जानीमः परन्तु एतत् सर्वं करणीयं चेत् प्राप्तज्ञानं तु ज्ञातव्यमेव भवति इदानीं पर्यन्तम् अस्माकम् आचार्याः आगताः इतोपि अग्रेपि तेषां विचारः स्यात् तत्र अस्माभिः अन्तः गत्वा चिन्तनं करणीयम् इति वस्तुतः एतादृशसम्मेलनस्य उद्देशः भवेत् अहं चिन्तयामि निश्चयेन एतस्य सम्मेलनस्य तादृशदृष्ट्या साफल्यं भवेत् इति संशयः नास्ति तदर्थं सर्वेषां यदा एतादृश सरस्वत्याः देव्याः मातुः अनुग्रहः भवतु इति आशास्य अहं मम कृते अत्र अवसरं कल्पितवद्भ्यः आचार्येभ्यः पुनरेकवारं भवतां वात्सल्यस्य पात्रमस्मि इति अभिमानेन समापयामि जयतु संस्कृतं जयतु भारतम्